वासुदेवाय नमः। विष्णु सहस्त्र नाम भगवान श्री हरि विष्णु अर्थात भगवान नारायण की 1000 नामों की वह श्रृंखला है जिसे जपने मात्र से मानव के समस्त दुख और कष्ट दूर हो जाते हैं। भगवान विष्णु की अगाध कृपा प्राप्त होती है। विष्णु सहस्त्र नाम का जाप करने से कोई ज्यादा नियम विधि नहीं है, परंतु मन में श्रद्धा और विश्वास अटूट होना चाहिए। भगवान की पूजा करने का विधान है। आपके पास पूजन की सामग्री हो या न हो, पर मन में अपने इष्ट के प्रति अगाध विश्वास और श्रद्धा अवश्य होनी चाहिए। ठीक उसी प्रकार विष्णु सहस्त्र नाम का पाठ करते समय आपके हृदय में भगवान श्री विष्णु अर्थात नारायण के प्रति पूर्ण प्रेम, श्रद्धा, विश्वास और समर्पण भाव होना अति आवश्यक है। जिस प्रकार की मनोस्थिति से होकर आप विष्णु सहस्त्र नाम का पाठ करेंगे, उसी मनोस्थिति में भगवान विष्णु आपकी पूजा को स्वीकार करेंगे और अपनी कृपा प्रदान करेंगे। भगवान विष्णु के सहस्त्र नामों का पाठ करने की महिमा अगाध है। श्री विष्णु भगवान के 1000 नामों के स्मरण मात्र से मनुष्य के पातकों का नाश हो जाता है। जो भी प्राणी भगवान विष्णु के 1000 नामों का स्मरण करता है, उसकी आयु, विद्या, यश, बल बढ़ने के साथ साथ वह संपन्नता, सफलता, आरोग्य और सौभाग्य प्राप्त करता है। उसकी समस्त मनोकामनाएं पूरी होती हैं और वह दैवीय सुख, ऐश्वर्य, संपदा के साथ साथ संपन्नता का भी स्वामी बनता है। विष्णु सहस्त्र नाम शुरू करने से पहले आपसे अनुरोध करूंगी, सनातन धर्म के प्रचार प्रसार के लिए इस चैनल को सब्सक्राइब अवश्य करें, साथ साथ वीडियो को अधिक से अधिक शेयर करें, साथ ही साथ कमेंट में ओम नमो भगवते वासुदेवाय अवश्य लिखें। ओम नमो भगवते वासुदेवाय नमः। ओम विश्वं विष्णु वक्टकारो भूत भव्य भवत् प्रभु भूतकृत भूत भृद्भावो भूतात्मा भूत भावनः भूतात्मा परमात्मा च मुक्तानां परमं गतिः अव्ययः पुरुष साक्षी क्षेत्रज्ञो अक्षर एव च योगो योग विदां नीता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान केशवः पुरुषोत्तमः सर्वः सर्वः शिवः स्थाणु भूताधिनिधि अव्ययः संभवो भावनो भर्ता प्रभुः प्रभु ईश्वरः स्वयंभू शंभुः आदित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमर प्रभु विश्वकर्मा मनुस्तुष्टा स्थविष्ठः स्थविरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतः त्रिककुब्धाम पवित्रं मंगलम परम ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिः आत्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वाधिः अच्युतः वर्षा कपिः अमेयात्मा सर्वयोग विनश्रुतः वसुः वसुमनाः सत्यः समात्मा समितः समः अमोघः पुंडरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुः विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतः स्थाणुः वरारोहो महातपाः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविद् अव्यंगो वेदांगो वेदविद् कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दष्टः चतुर्भुजः भ्राजिष्णु भोजनं भोक्ता सहिष्णुः जगदादिध्वजः अनुगो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशु अमोघः शुचि ऊर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिः महावीर्यो महाशक्तिः महादितिः
अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृधक् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दां पतिः मरीचिः दमनो हंसः सुपर्णो भुजगोत्तमः हरिहिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मषणः शास्ता विश्रुतात्मा सुरारिहा गुरुः गुरुत्तमो धामः सत्यः सत्यपराक्रमः निमिषो अनिमिषः सश्रग्वी वाचस्पति उदारिधिः अग्रणिः ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृतात्मा संवृतः संप्रमर्दिनः संवर्तको वह्निः अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधक विश्वभुक् विभुः सत्कर्ता सकृतः साधुः जुः नारायणो नरः विशिष्टः शिष्टकृत्शुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धसाधनः वृषाहि वृषभो विष्णुः वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो धुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः क्षिपिविष्टः प्रकाशनः ओजः तेजो द्युतिधरः प्रकाश आत्मा प्रतापनः ऋद्धः स्पष्टाक्षरो मंत्रः चंद्रांशुः भास्कर द्युतिः अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्म पराक्रमः भूत भव्य भवत्नाथः पवनः पावनो अनलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगाधिकृत युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्त रूपश्च सहस्रजित अनंतजित इष्टो विशिष्टः विशिष्टेष्टः शिखिंडी नहुषोवृखः क्रोधः क्रोधकृत्कर्ता विश्वबाहु महीधरः अच्युतः प्रतिथः प्राणः प्राणदो वासवानुजः अपामनिधिर् धिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कंदः स्कंदधरो ध्रुयो वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः अशोकः तारणः तारः शूरः शौरिः जनेश्वरः अनुकूलः वशतावर्तः पद्मे पद्मनिवेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्दिरिद्धो वृद्धात्मा महाक्षो गरुणध्वजः अतुलः शरभो भीमः समयज्ञो हरिहरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षिरो रोहितो मार्गो हेतुः दामोदरः सः महीधरो महाभागो वेगवान् अमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः पररिद्धिः परम स्पष्टः तुष्टः पुष्टः सुवेक्षणः रामो विरामो विरजो मार्गो नेयो नयो अनयः वीरः शक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः वैकुण्ठं पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्ध्वजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरः स्थाणुः प्रमाणं बीजं व्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विणः स्थविष्ठो अभूर्धर्म यूपो महामखः नक्षत्रनेमिः नक्षत्री क्षमः क्षामः समीहनः यज्ञ इज्यो महेजश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुगतः सुरत् मनोहरो जितक्रोधो वीरबाहुर्विदारिणः
स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्त धर्मकृत् धर्मी सदसक्षरम् अक्षरम् अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः गभस्ति नेमिः सत्सवस्था सिंहो भूतमहेश्वरः देवो देवेशो देवभृद्गुरुः उत्तरो गोपितिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूत भूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो अमृतपः सोमः पुरुजितपुरुषोत्तमः विनयो जयः सत्य सन्धो दर्शाः सात्वतां पतिः जीवो विनीता साक्षी मुकुन्दो अमितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयो अन्तकः अजो महारः स्वभाव्योजिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदी स्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गम्भीरो गहनो गुप्तश्चक्रगदाधरः वेदः स्वाङ्गो अजितः कृष्णो दृष्णः सङ्कर्षणो अच्युतः वरुणो वाणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहनहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुः गतिसत्तमः सुधन्वाखण्ड परुषदारुणो द्रविणप्रदः दिवे स्पृक् सर्वदृक् व्यासो वाचस्पतिः अयोनिजः त्रिसामासामगः साम निर्वाणभेषजं भिषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् सुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपितिर्गोप्ता वृषभाक्षो वृषप्रियः अनिर्वर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृत् शिवः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमातांवरः श्रीधः श्रीदशः श्रीनिवासः श्रीनिधिः श्रीभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः सक्षः स्वङ्गः सतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिमिच्छिन्न संशयः ीणा सर्वतः चक्षुरनीशः शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिस्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मति विक्रमः कालनेमिनिः वीरः शौर्यशूरजनीश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामेकान्तः कृतागमः अनिर्देश वपुर्विष्णुः वीरो अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत विब्रह्मा ब्रह्म ब्रह्म विवर्धिनः ब्रह्मवेद ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्राह्मण प्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियः स्तोत्रं स्तुति स्तोतारण प्रियः पूर्णः पूरयितः पुण्यः पूर्णकीर्तिर्नामयः मनोजो वस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुरसुमना हविः सद्गतिः सकृतिः सत्ता सद्भूतिः सत्यपरायणः सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतवासो वासुदेवः सर्वासु निलयो अनलः दर्पः दर्पदो द्रप्तो दुर्धरो अथा पराजितः विश्वमूर्तिर्महामूर्तिः दीप्तमूर्तिः अमूर्तिमान् अनेकमूर्तिव्यक्तः शतमूर्तिः शताननः एकोनैकाशवः कः यं यत तत्
पद्मोनुत्तमं लोकबन्धुः लोकनाथो माधवो भक्तवत्सलः सुवर्णो वर्णो हेमाङ्गो वारङ्गाचदनाङ्गदी वीरः विषमशून्यो घृताशीरचलश्चलः अमानी मानदो मान्यो लोकस्वामीति लोकधृक् सुमेधा विमेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोदितिधरः सर्वशस्त्रभृतां वरः निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिः चतुर्बाहुः चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् समावर्तो अनिर्वृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिराः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवा सुंदरा सुंदो रत्ननाभः सुलोचनः अर्को वासजना शृंगी जयन्तः सर्वविजयी सुवर्णबिन्दुरच्छोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो अनिलः अमृतांशो अमृतवंपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रु जिच्छत्रुतापनः नग्रोधो औदुम्बरो अश्वत्थः चाळूरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधः सप्तवाहनः अमूर्तिरनघो अचिन्त्यो भयकृतभयनाशिनः अणुव्रतकृशः स्थूलो गुणर्भ्रन्निर्गुणो महान् अधृतः स्वधृतः स्वस्यः प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकाम मदः आश्रमाश्रमणाच्छामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमेतां दमः अपराजितः सर्वसयो नियतां नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियारो अहरः प्रियकरत् प्रीतिवर्धनः विहाय सगति ज्योतिः सुरुचिहुत भुगभिविभु रविविरोचनः सूर्यः सविता रविलोचनः अनन्तो हुत भुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विणः सदामर्षि लोकधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रम्योर्जित शासनः शब्दतिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणाक्षमिणाम्बरः विद्युत्तमो वीतभयः पूर्णश्रवणकीर्तनः उत्तारणो दुष्कृतितः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तर्षिः जितमन्युभयापः चतुरश्रो गम्भीरात्मा विदिशो व्याधिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरोर्चिराङ्गदः जननो जन्म जन्मादिः भीमो भीम पराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्रामनिलयः प्राणभृग् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरागतिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत यज्ञगृहमन्नाद एव च आत्मयोनि स्वयं जातो वैखाना सामगायनः देवकी नन्दनः सृष्टा क्षितीशः पापनाशनः शङ्खभ्रन्नन्दकी चक्री शङ्खगन्धन्वा गदाधरः रथाङ्गपाणिर्क्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ओम नमः इति वनमाली गदी शांकृगी शंखी चक्री च नंदकी श्रीमान नारायणो विष्णु वासुदेवो अभिरक्षतु।